ॐ श्रीगणेशाय नमः अतः माता अष्टोत्तरशत नामावली ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महमायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः पद्मनिलयाय नमः ॐ पद्माक्षेय नमः ॐ पद्मवक्त्राय नमः ॐ शिवानुजाय नमः ॐ पुस्तकद्रते नमः ज्ञानमुद्राये नमः ॐ रमाये नमः पराय नमः ॐ कामरूपाय नमः ॐ महाविद्याये नमः ॐ महापातनाशिन्ये नमः ॐ महाश्रयाये नमः ॐ मालिन्ये नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्साहाय नमः ॐ दिव्याङ्गायै नमः ॐ शूरवन्दिताय नमः ॐ महाकाल्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ सीतायै नमः ॐ विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालाय नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनाय नमः ॐ चन्द्रलेखाविभूषिताय नमः ॐ सावित्रे नमः ॐ शाय नमः ॐ देवे नमः ॐ दिव्य दिव्यलङ्कारभूषितायै नमः ॐ वाग्देवे नमः ॐ वसुधाये नमः ॐ तीव्राय नमः ॐ महाभद्राय नमः ॐ महाबलाये नमः ॐ महाभोगदाय नमः ॐ भारत्ये नमः ॐ भामाये नमः ॐ गोविन्दाय नमः ॐ गोमत्यै नमः ॐ शिवायै नमः ॐ जटिलायै नमः ॐ विन्ध्यवासाय नमः ॐ विन्ध्याचलविराजतायै नमः ॐ चण्डिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्मयै नमः ॐ ब्रह्मज्ञानिकसाधनाय नमः ॐ सौदमिन्ये नमः ॐ सुधमूर्त्ये नमः ॐ सुभद्राय नमः ॐ शपूजिताय नमः ॐ सुवासिन्यै नमः ॐ शूनसाय नमः ॐ विनिद्राये नमः ॐ पद्मलोचनाये नमः ॐ विद्यरूपाय नमः ॐ विशालाक्षे नमः ॐ ब्रह्मजायायै नमः ॐ महाफलायै नमः ॐ त्रैमूर्तये नमः ॐ त्रिकाग्नाय नमः ॐ त्रिगुणाय नमः ॐ शास्त्ररूपिण्ये नमः ॐ शुम्भासुरप्रमथिन्यै नमः ॐ शुभदायै नमः ॐ स्वरात्मिकाय नमः ॐ रक्तबीजहिन्त्रये ॐ रक्तबीजनिहन्त्रये नमः ॐ चामुण्डायै नमः ॐ अम्बिकायै नमः ॐ मुण्डकायप्रहरणाय नमः ॐ धूम्रलोचनमर्दनाय नमः ॐ शर्वदेवस्तुताय नमः ॐ सौम्याय नमः ॐ सुरासुरनमस्कृताय नमः ॐ कालरात्रे नमः ॐ ॐ कलाधारायै नमः ॐ ॐसौभाग्यदाहिन्ये नमः ॐ वाग्देव्यै नमः ॐ वरारोहायै नमः ॐ वाराह नमः ॐ वारिझासनाये नमः ॐ चित्राम्बराय नमः ॐ चित्रगन्धाये नमः ॐ चित्रमाल्विभूषिताय नमः ॐ कान्ताये नमः ॐ कामप्रदाय नमः ॐ वन्ध्याये नमः ॐ विद्यादर्शपूजिताय नमः ॐ श्वेतासनाय नमः ॐ नीलभुजाय नमः ॐ चतुर्वर्गफलप्रदाय नमः ॐ चतुरानन्दसाम्राज्याय नमः ॐ रक्तमध्याय नमः ॐ निरञ्जनाय नमः ॐ हंसासनाय नमः ॐ नीलजङ्गाय नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः इति श्रीसरस्वतीमाता अष्टोत्तरशत् नामावली